रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः चतुर्थः पाठः हास्य बाल कवि सम्मेलनम् विविध वेशभूषाधारिणः चत्वारः बालकवयः मञ्चस्य उपरि उपविष्टाः सन्ति अधः श्रोतारः हास्य कविता श्रवणाय उत्सुकाः सन्ति कोलाहलं च कुर्वन्ति संचालकः अलं कोलाहलेन अद्य परम हर्षस्य अवसरः यत् अस्मिन् कवि सम्मेलने काव्यहंतारः कालयापकाश्च भारतस्य हास्य कवि गंधराः समागताः सन्ति एहि करतल ध्वनिना वयम् एतेषां स्वागतं कुर्मः गजाधरः सर्वेभ्यो रसिकेभ्यो नमो नमः प्रथमं तावद् अहम् आधुनिकं वैद्यम् उद्दिश्य स्वकीयं काव्यं श्रावयामि वैद्यराज नमस्तुभ्यं यमराज सहोदरा यमस्तु हरति प्राणान् वैद्यः प्राणान् धनानि च सर्वैः उच्चैः हसन्ति कालांतकः अरे वैद्यास्तु सर्वत्र परन्तु नौते मादृशाः कुशलाः जनसंख्या निवारणे ममापि काव्यम् इदं श्रृण्वन्तु भवन्तः चितां प्रज्वलितां दृष्ट्वा वैद्यो विस्मयमागतः नाहं गतो न मे भ्राता कस्येदं हस्तलाघवम् सर्वे पुनः हसन्ति तुन्दिलः तुन्दस्य उपरि हस्तम् आवर्तयन् तुन्दिलोऽहं भो ममापि इदं काव्यं श्रूयतां जीवने धार्यतां च परान्नं प्राप्य दुर्बुद्धे मा शरीरे दयां कुरु परान्नं दुर्लभं लोके शरीराणि पुनः पुनः सर्वे पुनः अट्टहासं कुर्वन्ति चार्वाकः आम आम शरीरस्य पोषणं सर्वथा उचितमेव यदि धनं नास्ति तदा ऋणं कृत्वापि पौष्टिकः पदार्थः एव भोक्तव्यः तथा कथयति चार्वाक कविः यावत् जीवेत् सुखं जीवेत् ऋणं कृत्वा घृतं पिबेत् तर्हि ऋणस्य प्रत्यर्पणं कथं चार्वाकः श्रुतां मम अवशिष्टं काव्यं घृतं पीत्वा श्रमं कृत्वा ऋणं प्रत्यर्पयेत् जनः काव्यपाठश्रवणेन उत्प्रेरितः एकः बालकोऽपि आशुकवितां रचयति हासपूर्वकं च श्रावयति बालकः श्रूयतां श्रूयतां भो ममापि काव्यं गजाधरं कविं चैव तुन्दीलं भोज्यलोलुपं कालांतकं तथा वैद्यं चार्वाकं च नमाम्यहम् काव्यं श्रावयित्वा हा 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 इति कृत्वा हसति अन्ये चापि हसन्ति सर्वे गृहं गच्छन्ति शब्दार्थाः अधः नीचे कोलाहलं शोर काव्यहंतारः काव्यको नष्ट करने वाले कालयापकाः समय बर्बाद करने वाले धुरंधराः अग्रणी श्रेष्ठ एहि आए कर तल ध्वनिना तालियों से
और रसिकेभ्यः नीरस जनों को स्वकीयम् अपने मादृशाः मेरे जैसे हस्तलाघवम् हाथ की सफाई तुंदस्य तोंद के आवर्तयन फेरता हुआ धार्यताम धारण करें परान्नम दूसरों के अन्न को पौष्टिकः पुष्टि देने वाला प्रत्यर्पणम लौटाना अवशिष्टम बचा हुआ शेष उत्प्रेरितः प्रेरित हुआ श्रावयति सुनाता है भोज्य लोलुपम खाने का लोभी अभ्यासः उच्चारणम कुरुत उपरि अधः उच्चैः नीचैः बहिः अलम् कदापि अन्तः पुनः कुत्र कदा एकदा